ब्रह्मा
कान घेतले सवाचितफलमवाप्नोति यस्साज्यसमिदभिर्यजति ससरवल्लभते ससरवल्लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवरजस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद भवति स सर्वविद भवति य एवं वेद इत्युपनिषद ॐ भद्रं कर्णेभिश्रमदेवाः भद्रं पश्येमाक्षभिरयतराः स्थिरैरङ्गैस्तुष्टुवांसस्तनोभिः यशेम देवहितयदायुः ॐ स्वस्ति नरिन्द्रो वृद्धश्रमाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ता वक्रतुण्ड महाकाय सूर्यकोटिः समप्रभ निर्विघ्नं देव सर्वकार्येषु सर्वदा श्रीगणेशाय नमः नारद उवाच प्रणम्य